आतून इन्द्रक्षुमन्तम् चित्रम् ग्राभम् सङ्गृभाय महाहस्तेन दक्षिणेन विद्माहित्वा तु विकूर्मिन् तु विदेष्णम् तु विमघम् तु विमात्रमवोभिः न हित्वा शूरदेवानमर्ता सोदित्सन्तम् भीमन्नगाम् वारयन्ते एतोऽन्विन्द्रम् स्तवामेषानम् वस्वस्वराजम् न राधसामर्धिषन्नः प्रस्तोषदुपगासि षट्स्रवत्सामगीयमानम् अभिराधसा जुगुरत् आनो भरदक्षिणेनाभिसव्येन प्रमृश इन्द्रमानो वसोर्निर्भाग उपक्रमस्वाभरधृषता धृष्णो जनानाम् अदाशूष्टरस्य वेदाः इन्द्रय उनुते अस्ति वाजो विप्रेभिः सनित्वः अस्माभिः सुतम् सनुहि सद्यो युवस्ते वाजा अस्मभ्यम् विश्वश्चन्द्राः वशैश्च मक्षूजरन्दे। ॐ